श्री यति राजाय विवेकानंद सूरये सचित सुख स्वरूपाय स्वामिने तापहारिणे ब्रह्मा गुरु विष्णु गुरु देव नमः गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः। यह अस्माभिः कुत्र स्थितम् अवच्छेदकता विषये अवच्छेदकता पर्याप्ति विषये वक्तव्यम् आसीत्। एकं तु उदाहरणं मया यः उक्तं भवान् वह्निर्नास्ति मानसि वह्निर्नास्ति इत्यनयोः प्रतीत्योः वैलक्षण्यम् अवच्छेदकता वैलक्षण्येन भवति। प्रतीत्यो इत्यपेक्षया अभावयोर्वैलक्षण्यं ब्रूमः। मानसि मन्दिर्नास्ति प्रतीतिसिद्धा एकः अभावः, मन्दिर्नास्ति प्रतीतिसिद्धा एकः अभावः। इदं चिन्तितं भवद्भिः आम्? कुतः भेदः द्वयो अभावयोः? एकत्र प्रतियोगितावच्छेदकं महानसीयत्वं बन्धित्वं मानस्य बन्धिर्नास्ति इत्यत्र, अपरत्र अस्ति केवलं बन्धित्वं। तत्र एकत्र महानसीयत्वे बन्धित्वे च पर्याप्तम्, अपरत्र बहिर् केवलं बन्धित्वे इति भेदः अस्ति। आम्, इदानीं इयम् अवच्छेदकता द्वेधा उच्यते। इयं अवच्छेदकता मास्तु, इयं पर्याप्तिः द्वेधा उच्यते। एका न्यूनवारकपर्याप्तिः, एका इतरवारकपर्याप्तिः। इदं ज्ञायते भवद्भिः? नास्ति महोदय। एका न्यूनवारकपर्याप्तिः, एका इतरवारकपर्याप्तिः इति उच्यते। पश्यतु, मानसि वह्निर्नास्ति इत्यत्र वह्नौ प्रतियोगिता अस्ति। तर्हि प्रतियोगितावच्छेदकं वह्नित्वं महानसीयत्वञ्च, तत्र महानसीयत्वे वह्नित्वे च अवच्छेदकता। तर्हि महानसीयत्वनिष्ठ अवच्छेदकता अथ च वह्नित्वनिष्ठ अवच्छेदकता निरूपिका प्रतियोगिता। खलु तादृशप्रतियोगितानिरूपक अभावः यत्र अवच्छेदकतानिरूपकत्वम् अवच्छेद्ये उच्यते, तत्र न्यूनवारकपर्याप्तिरिति उच्यते। अत्रैव अत्र महानसीयत्वनिष्ठ अवच्छेदकता अथ च वह्नित्वनिष्ठ अवच्छेदकता तन्निरूपिका वह्निनिष्ठप्रतियोगिता, अत्र अवच्छेदकता निरूपकत्वं प्रतियोगितायां, प्रतियोगितानिरूपक अभावः। भवन्तः पूर्वपक्षव्याप्तिं पठितवन्तो वा? साध्याभावनिरूपितवृत्तित्वाभावः। आम्, पठितम्। आम्, स्मरन्ति सर्वे? अन्य स्मरन्ति वा?
तर्हि तत्र कथमस्ति, इदं प्रसिद्धमस्ति यतः तद् उदाहरणं स्वीकरोमि. भवन्तः स्मरन्ति चेत् इदम् उदाहरणं स्वीकरोमि, अन्यथा न स्वीकरोमि. व्याप्तिपाठने मम तात्पर्यं नास्ति. साध्यावृत्तित्वाभावः तर्हि पश्यतु, वृत्तित्वाभावः अन्ततो गत्वा तत्र अस्ति. तर्हि स वृत्तित्वाभावः कीदृशः? वृत्तित्वनिष्ठ प्रतियोगितानिरूपक अभावः, एवं खलु? वृत्तित्वनिष्ठप्रतियोगितानिरूपकः अभावः. प्रतियोगिता कीदृशी इत्युक्तौ, वृत्तित्वत्वनिष्ठावच्छेदकतानिरूपिका अथ च अधिकरणनिष्ठावच्छेदकतानिरूपिका. इदं गृहीतम्? एवमस्ति. इयं विशिष्टा वृत्तिता अस्ति, नाम केवलं वृत्तित्वं नास्ति इत्यभावः भवता नोक्तः. अधिकरणनिरूपितवृत्तित्वं नास्ति इत्यभावः. पुनः अधिकरणं कीदृशम् इत्युक्तौ, अभावस्य अधिकरणं. तर्हि अभाववन्निरूपितवृत्तित्वं नास्ति इत्यभावः. अभावः पुनः कीदृशः? साध्यस्य. तर्हि साध्याभाववन्निरूपितवृत्तित्वाभावः. एकत्र नाम सर्वं विशेषणभावापन्नाः पदार्थाः अत्र प्रविष्टाः सन्ति. अस्माकं पाठकाले एवम् उदाहरणमासीत्, इदम् एते महोदयाः कदाचित् जानेयुः, काश्यां परम्परया इदं पाठयन्ति. तत्र गङ्गायाः उदाहरणं वदन्ति. गङ्गा काश्यां प्रवहति खलु, भवतां पार्श्वे प्रवहति. तर्हि गङ्गाया वर्तते, सा एकदा तस्याः श्लेष्मा जाता, कफा जातः, अतः सा वैद्यस्य निकटे गता. तदा वैद्येन उक्तं, ब्राह्मणग्रामीय शिवमन्दिरीय निम्बवृक्षीय गुडशवल्लिं गृहीत्वा तस्याः वल्ल्याः क्वाथं कृत्वा पिब, तव श्लेष्मा गमिष्यति. गृहीतं वा? ब्राह्मण के गांव में जो शिव मंदिर हो, उस शिव मंदिर के ऊपर को कोई नीम वृक्ष हो, उस नीम के वृक्ष के ऊपर कोई गुड़ुचवल्ली हो. गुड़ुच जानते हैं ना आप लोग? गिलोय बोलते हैं उसको हिंदी भाषा में, गिलोय कहते हैं. अधुना सर्वै ज्ञातमस्ति कोरोना काले. तर्हि गुड़ुचं तादृश गुड़ुचवल्ल्याः क्वाथं कृत्वा पानं कर्तव्यं. तर्हि गंगा तत् स्वीकर्तुं निर्गता. तर्हि यत्र एकत्र गुडुचवल्ली लब्धा, सा तु अश्वत्थवृक्षे विद्यमाना गुडुचवल्ली वर्तते. तर्हि सा कीदृश, इदं ज्ञायते, ज्ञातं भवता किम् उदाहरणं दत्तं मया? तद्वदेव नाम कथमस्ति, गुडुचवल्ल्याः विशेषणमस्ति निम्बवृक्षः, कुतः निम्बवृक्षीयगुडुचवल्ली, निम्बवृक्षस्य उपरि विद्यमाना. निम्बवृक्षः पुनः कीदृशः? यः शिवमन्दिरस्य उपरि भवेत्. पुनः शिवमन्दिरं कीदृशं? ग्रामे ग्रामे शिवमन्दिरं भवति, ब्राह्मणग्रामे शिव विद्यमानं शिवमन्दिरं. तर्हि इति रीत्या किं भवति? एकैकं सर्वत्र विशेषणम् अस्ति. एवमेव साध्याभावाधिकरणनिरूपितवृत्तित्वाभावः इत्यत्रापि वृत्तित्वं तत्र प्रतियोगिताविशेषणं,
प्रतियोगिताया अवच्छेदकं वृत्तित्वत्वं एवमेव अधिकरणमपि अधिकरणे अभावः विशेषणम् अभावे साध्यं विशेषणम् तस्मात् साध्यं अभावः अधिकरणं तन्निरूपित वृत्तित्वं तन्नास्ति इत्यभावः इदं गृहीतम् अन्ये सन्ति नयनः मयल् मलयः अयं पात्र आमां गृहीतमिदं सौरभः अद्य नास्ति तस्य ग्रामे अतीव वृष्टिः अस्ति ते सर्वे स्वस्वगृहे विद्यमानाः सन्ति अधुना अत्र कोऽपि नास्ति सर्वे गृहे सन्ति अहं विश्वविद्यालये अस्मि तर्हि वृत्तित्वस्य विशेषणं भवति यथा वृत्तित्वत्वम् एवम् अधिकरणम् अधिकरणस्य विशेषणं भवति अधिकरणत्वम् अभावश्च अभावस्य विशेषणं भवति अभावत्वं साध्यञ्च तर्हि साध्याभाव अधिकरणनिरूपितवृत्तित्वं नास्ति अयम् अभावः एकः विशिष्टः अभावो भवति तर्हि पश्यतु वृत्तित्वाभावश्चेत् वृत्तित्वे प्रतियोगिता प्रतियोगितावच्छेदकं वृत्तित्वत्वम् अधिकरणञ्च यदा पूर्वोक्तस्थले महानसीयत्वम् अवच्छेदकमासीत् यतोहि वह्नौ विशेषणद्वयं महानसीयत्वम् वह्नित्वम् एवमेव वृत्तित्वे विशेषणद्वयं वृत्तित्वत्वम् अधिकरणञ्च तर्हि उभयत्र प्रतियोगितावच्छेदकता पुनः अधिकरणेपि विशेषणम् एकं वर्तते अधिकरणत्वम् अभावश्च तर्हि अभावनिष्ठ अवच्छेदकतावच्छेदकं भवति अधिकरणत्वम् अभावश्च पुनः अभावे अवच्छेदकता अभावे विशेषणद्वयम् अभावत्वं वह्निश्च साध्यञ्च तर्हि अभावत्वेऽपि अवच्छेदकता साध्ये च अवच्छेदकता तर्हि अयम् अभावः कीदृशो भवति नाम साध्यनिष्ठ अवच्छेदकता निरूपिका अथ च अभावत्वनिष्ठ अवच्छेदकता निरूपिका भवति अभावनिष्ठ अवच्छेदकता अभावनिष्ठ अवच्छेदकता निरूपिका अथ च अधिकरणत्वनिष्ठ अवच्छेदकता निरूपिका भवति अधिकरणनिष्ठ अवच्छेदकता अधिकरणनिष्ठ अवच्छेदकता निरूपिका अथ च वृत्तित्वत्वनिष्ठ अवच्छेदकता निरूपिका भवति वृत्तित्वनिष्ठ प्रतियोगिता तत् प्रतियोगिता निरूपकः अभावः अयं साध्याभावाधिकरणनिरूपितवृत्तित्वं नास्ति इत्यभावः गृहीतं भवता तर्हि इयं न्यूनवारकपर्याप्तिः इति उच्यते एवमेव एका इतरवारकपर्याप्तिर्भवति अत्रैव सा द्रष्टुं शक्यते यथा वृत्तित्वनिष्ठप्रतियोगितानिरूपका अभावः तर्हि साध्याभावाधिकरणनिरूपितवृत्तित्वाभावः इत्यत्र सर्वं पश्यामश्चेत् साध्यनिष्ठावच्छेदकतानिरूपिका अथ च अभावत्वनिष्ठावच्छेदकता न अन्यथा उच्यते मया साध्यनिष्ठावच्छेदकता भिन्ना अथ च अभावत्वनिष्ठावच्छेदकता भिन्ना या अवच्छेदकता तद् अनिरूपिका या अभावनिष्ठावच्छेदकता
तद्भिन्ना अथ च अधिकरणत्वनिष्ठावच्छेदकता भिन्ना यावच्छेदकता तद अनिरूपिका अधिकरणनिष्ठावच्छेदकता तद्भिन्ना अथ च वृत्तित्वत्वनिष्ठावच्छेदकता भिन्नाया अवच्छेदकता तद अनिरूपिका वृत्तित्वनिष्ठ प्रतियोगिता तन्निरूपक अभाव। इदं किञ्चित् नूतनम् अभात् भवताम्। सही कथा एकवारम् वदामि, अवश्यं वदामि। लघु उदाहरणं गृह्णामि, पश्यतु। मानसि बन्धिर्नास्ति इत्यत्र इतरवारः पर्याप्ति कथं भवति? महानसीयत्वनिष्ठ अवच्छेदकता भिन्ना अथ च वृत्तित्व वन्यत्वनिष्ठ अवच्छेदकता भिन्ना या अवच्छेदकता तद अनिरूपिका या वन्यनिष्ठ प्रतियोगिता तन्निरूपक अभाव। पश्यतु कथमस्ति, महानसि वन्यर्नास्ति इत्यत्र वह्नौ या प्रतियोगिता सा महानसीयत्वनिष्ठावच्छेदकता निरूपिका भवति न वा? आम् भवति। वन्यत्वनिष्ठावच्छेदकता निरूपिका भवति न वा? आम् भवति। घटत्वनिष्ठावच्छेदकता निरूपिका भवति न वा? न भवति। न भवति। न भवति। न भवति खलु। तर्हि इयं प्रतियोगिता कीदृशी जाता इत्युक्तौ, महानसीयत्वनिष्ठावच्छेदकता भिन्ना अथ च वन्यत्वनिष्ठावच्छेदकता भिन्ना या घटत्वनिष्ठावच्छेदकता तद् अनिरूपिका वन्यनिष्ठप्रतियोगिता जाता, एवं खलु? नाम एतद्वयनिष्ठावच्छेदकता भिन्ना या अवच्छेदकता तद् अनिरूपिका भवति वन्यनिष्ठप्रतियोगिता तन्निरूपकः अयमभावः। तर्हि अयमभावः द्वेधा अस्माभिः उपपादयितुं शक्यते। कथम्? एकं तु महानसीयत्वनिष्ठावच्छेदकता अथवा च वन्यत्वनिष्ठावच्छेदकता निरूपिकाया प्रतियोगिता तन्निरूपकः अभावः, महानसि वन्यः नास्ति इत्यभावः। इदं सुलभम्? अयमेव अभावः कथं वक्तुं शक्यते? महानसीयत्वनिष्ठावच्छेदकता भिन्ना अथ च वह्नित्वनिष्ठावच्छेदकता भिन्ना या अवच्छेदकता इत्युक्तौ जगति विद्यमाना सर्वापि अवच्छेदकता, घटत्वे पटत्वे मठत्वे यत्र क्वचित् विद्यमाना अवच्छेदकता सा एतदवच्छेदकता भिन्ना, एवं खलु? तर्हि महानसीयत्वनिष्ठावच्छेदकता भिन्ना अथ च वह्नित्वनिष्ठावच्छेदकता भिन्ना या अवच्छेदकता तद् अनिरूपिका या प्रतियोगिता का भवति? इयमेव भवति, महानसि वन्यनिष्ठप्रतियोगिता एव भवति, अन्या काचित् प्रतियोगिता न भवति। गृहीतम्? तादृशप्रतियोगिता निरूपका अभावः। इयम् इतरवारकपर्याप्तिः। इदमेव मया साध्याभावाधिकरणनिरूपितवृत्तित्वाभावः इत्यत्र उक्तमासीत्। साध्यनिष्ठावच्छेदकता भिन्ना अथ च अभावत्वनिष्ठावच्छेदकता भिन्ना या अवच्छेदकता उदासीनपदार्थनिष्ठावच्छेदकता तद् अनिरूपिका अभावनिष्ठावच्छेदकता। यतोहि अभावनिष्ठावच्छेदकता सा तु साध्यनिष्ठावच्छेदकता निरूपिका एवम् अभावत्वनिष्ठावच्छेदकता निरूपिका, तद्भिन्ननिष्ठावच्छेदकता निरूपिका न भवति। एकं क्षणम्।
एवञ्च अभावनिष्ठा यावच्छेदगता सा अभावत् साध्यनिष्ठावच्छेदकता भिन्ना अथ च अभावत्वनिष्ठावच्छेदकता भिन्ना या अवच्छेदकता तत् अनिरूपिका भवति, निरूपिका न भवति। एवम् अभावनिष्ठाया अवच्छेदकता अथ च अधिकरणत्वनिष्ठावच्छेदकता यावच्छेदक अभावनिष्ठावच्छेदकता भिन्ना अथ च अधिकरणत्वनिष्ठावच्छेदकता भिन्ना या अवच्छेदकता उदासीनपदार्थनिष्ठावच्छेदकता तद् अनिरूपिका भवति अधिकरणनिष्ठावच्छेदकता। एवम् अधिकरणनिष्ठावच्छेदकता भिन्ना अथ च अवच्छेदकता भिन्ना या अवच्छेदकता उदासीनपदार्थनिष्ठावच्छेदकता तद् अनिरूपिका भवति वृत्तित्वनिष्ठप्रतियोगिता। एवं खलु? तादृशप्रतियोगितानिरूपकः अभावः इति रीत्या अत्र इतरवारकपर्याप्तिः अस्माभिः चिन्तिता। प्रकृतम् अनुसराम, अत्र किञ्चित् ज्ञातव्यमस्ति वा भवद्भिः? पश्यतु एतेन वारणं कथं क्रियते, एकम् उदाहरणं दर्शयामि। इतः परं एतत् पठनस्य भवतां कदा अवसरो भवेत् न ज्ञायते। इतरवारकपर्याप्त्या किं वार्यते? साध्याभावाधिकरणनिरूपितवृत्तित्वाभावः इत्यत्र पश्यामः। एकं लघु उदाहरणं दर्शयामि, पश्यतु। महानसि वह्निर्नास्ति इत्यत्रैव महानसे बहुविधा वह्निर्भवति, लोहिता वह्निर्भवति, पीता वह्निर्भवति, इदानीं सम्प्रति सर्वत्र नीलः वह्निर्भवति। तर्हि केनचित् उक्तं महानसि वह्निर्नास्ति इत्यभावः। तर्हि अयं महानसि वह्निर्नास्ति इत्यभावः अयं महानसि वह्निर्नास्ति इत्येकः अभावः। द्वितीयः महानसीयरक्तवह्निर्नास्ति इत्यभावः। भवतां मानसे यदि रक्तबन्धिर्नास्ति तर्हि महानसि रक्तबन्धिर्नास्ति इत्यभावः। तर्हि अत्र कथं भेदः जायते? महानसि वह्निर्नास्ति इत्यत्र तु महानसीयत्वनिष्ठावच्छेदकता भिन्ना अथ च वह्नित्वनिष्ठावच्छेदकता भिन्ना या अवच्छेदकता घटत्वादिनिष्ठावच्छेदकता तद् अनिरूपिका भवति प्रतियोगिता। महानसि रक्तबन्धिर्नास्ति इत्यत्र महानसीयत्वनिष्ठावच्छेदकता भिन्ना अथ च वह्नित्वनिष्ठावच्छेदकता भिन्ना या अवच्छेदकता रक्तत्वनिष्ठावच्छेदकता। अत्र रक्तत्वम् अतिरिक्तं प्रविष्टम्। मानसित्वनिष्ठावच्छेदकता भिन्ना इयम् अवच्छेदकता, वह्नित्वनिष्ठावच्छेदकता भिन्ना इयम् अवच्छेदकता नाम रक्तत्वनिष्ठावच्छेदकता। तन्निरूपिका भवति इयं प्रतियोगिता, अनिरूपिका न भवति। अतः अयमभावः भिद्यते। साध्याभावाधिकरणनिरूपितवृत्तित्वं नास्ति इत्यभावः एवं साध्याभावाधिकरणह्रदनिरूपितवृत्तित्वं नास्ति इत्यभावः अनयोर्वैलक्षण्यमस्ति। साध्याभा अत्र किं भवति? उभयत्र साध्यम् अभावः इदं समानं, किन्तु एकत्र ह्रदत्वे अतिरिक्ता अवच्छेदकता भवति। कुतः ह्रदत्वेन ह्रदा भासते,
अतः वृत्तित्वनिष्ठ किमुच्यते अधिकरणनिष्ठावच्छेदकता भिन्ना अथ च वृत्तित्वत्वनिष्ठावच्छेदकता भिन्ना या अवच्छेदकता हृदत्वनिष्ठावच्छेदकता तन्निरूपिका भवति अत्र वृत्तित्वनिष्ठप्रतियोगिता। गृहीतमिदम्? आं गृहीतम्। हा, इति रीत्या इतरवारकपर्याप्तिं निवेश्य न्यूनवारकपर्याप्तिं निवेश्य च अभावः परिष्क्रियते। प्रकृते अस्माकं कुत्र क्लेशः जातः? भवता तद्धर्मनिष्ठ अभेदसम्बन्धावच्छिन्नप्रकारतानिरूपितविशिष्यतावच्छेदकतासम्बन्धेन शाब्दबुद्धिं प्रति तद्धर्मभेदः कारणम् इति यदा उक्तम् ततः परं घटस्सः सः घटः एतद् उभयत्र भवतां क्लेशः जातः। अतः भवता धर्मितावच्छेदकता एवं प्रकारतावच्छेदकता च निर्वच्छिन्नत्वेन विशेषणीया इति उक्तम्। तर्हि तद्धर्मनिष्ठनिर्वच्छिन्नावच्छेदकता तद्धर्मनिष्ठ अभेदसम्बन्धावच्छिन्न अशुद्धं जातं तद्धर्मनिष्ठनिर्वच्छिन्नावच्छेदकता निरूपक अभेदसम्बन्धावच्छिन्न प्रकारतानिरूपितविशेष्यता निरूपितनिर्वच्छिन्नावच्छेदकतासम्बन्धेन शाब्दबुद्धिं प्रति तद्धर्मभेदः कारणम् इति भवता परिष्कारः कृतः, सम्बन्धः परिष्कृतः। इदानीं घटो नीलघटः इत्यत्र चिन्ता वर्तते। अहं सकृत् पुस्तकम् उद्घाटयामि। घटो नीलघटः इत्याद्यन्वयबोधस्य प्रामाणिकत्वे अन्यत्र दर्शितरीत्या सोऽप्युपपादनीयः। तर्हि अत्रापि अस्माभिः पर्याप्तिर्निवेशनीया भवति। पश्यतु, घटः विशेष्यः, घटत्वं धर्मितावच्छेदकं, नीलघटः अभेदसम्बन्धेन प्रकारः, तत्र प्रकारतावच्छेदकं घटत्वं नीलत्वञ्च। अत्र शाब्दबोधः इष्टः, प्रामाणिकत्वे इत्यत्र यदि प्रामाणिकत्वम् अस्ति तर्हि उपपादनीयः। यदि प्रामाणिकत्वम् अस्ति इत्युक्तौ विधेयांशे अधिकं भासते इति कृत्वा कथञ्चिदयम् उपपादनीयः इष्यते चेत् अस्तु नाम, अन्यथा तु घटो घट इतिवदेव इदमस्ति इति आशयः। तर्हि कथम् उपपादनीयः? घटत्वनिष्ठ अत्र प्रकारता घटे प्रकारतावच्छेदकं घटत्वं, तर्हि तद्धर्मपदेन घटत्वं गृहीतम्। तद्धर्मनिष्ठ तद्धर्मनिष्ठ अवच्छेदकता भिन्ना या अवच्छेदकता तद् अनिरूपिका या अभेदसम्बन्धावच्छिन्न प्रकारता। किं भोः इदानीं कथमस्ति? तद् भवता यः परिष्कारः कृतः तादृशपरिष्काररीत्या अत्र शाब्दबोधो न भवति, यतोहि घटे घटत्वं प्रकारः च प्रकारः विधेयांशे यद्यपि अधिकं भासते तथापि तद्धर्मनिष्ठ
घटत्वनिष्ठ निरवच्छिन्नावच्छेदकता निरूपिका या अभेद संबंधावच्छिन्न प्रकारता घटनिष्ठ प्रकारता तादृश प्रकारता निरूपित विशेष्यता घटे विशेष्यता निरूपित निरवच्छिन्न अवच्छेदकता संबंधेन शाब्दबोधा घटत्वे जायते इतो हि घटत्वं स्वरूपता भासते इति कृत्वा तन्निष्ठा अवच्छेदकता निरवच्छिन्नैव एवं खलु मलय न गृहीतं सम्यक् गृहीतं वा न गृहीतं वदामि भवता पूर्वम् एवं परिष्कारः कृतः खलु तद्धर्मनिष्ठनिरवच्छिन्नवच्छेदकता निरूपिताया अभेदसम्बन्धावच्छिन्नप्रकारता तन्निरूपितविशेष्यतावच्छेदकतासम्बन्धेन शाब्दबोध्यं प्रति तद्धर्मभेदः कारणम् इति कार्यकारणभावः कृतः खलु तर्हि इदानीं किं भवति तद्धर्मपदेन अस्माभिः घटत्वं गृहीतं तद्धर्मनिष्ठ अवच्छेदकता निरवच्छिन्न प्रकारांशे नीलघटो नीलघट इत्यत्र प्रकारांशे घटत्वं भासते स्वरूपता एव भासते घटांशे अतिरिक्तम् इतोपि विशेषणमस्ति नीलत्वं तत्रापि अवच्छेदकता अस्ति घटत्वेपि अवच्छेदकता अस्ति किन्तु घटत्वे अवच्छेदकता सा निर्वच्छिन्नैव अस्ति यतो हि घटत्वं स्वरूपतः भासते एवं खलु तर्हि तद्धर्मपदेन घटत्वं गृहीतं घटत्वनिष्ठ निरवच्छिन्न अवच्छेदकता निरूपिका या अभेदसम्बन्धावच्छिन्न प्रकारता कुत्र वर्तते नीलघटे घटे मलयेन ज्ञातं न वा आमाम् घटत्वनिष्ठ निरवच्छिन्न अवच्छेदकता निरूपिता अभेदसम्बन्धावच्छिन्न प्रकारता कुत्र वर्तते नीलघटे घटे इत्येव घटांशे नीलत्वं विशेषण अतिरिक्तं घटे तर्हि प्रकारता निरूपित विशेष्यतावच्छेदकता कुत्र अस्ति घटत्वे घटत्वे खलु आमाम् तर्हि अत्र पूर्वोक्तयथा परिष्काररीत्या तद्धर्मनिष्ठ निरवच्छिन्न अवच्छेदकता निरूपक अभेदसम्बन्धावच्छिन्न प्रकारता निरूपित विशेष्यतावच्छेदकता नाम निरवच्छिन्न विशेष्यतावच्छेदकता सा घटत्वे वर्तते पुनर्वदामि पश्यतु भवतां पुरस्तात् घटः विशेष्यविधया भासते एतादृशं चित्रं कृतमस्ति वा अथवा घटः दृश्यते वा विशेष्यविधया आम् कृतं तत्र अभेदसम्बन्धेन घटः भासते प्रकारविधया तत्र घटे पुनः प्रकारद्वयम् एकं तु घटत्वं तदुपरि नीलत्वञ्च घटे एव घटत्वं नीलत्वञ्च तर्हि घटत्वे अवच्छेदकता अवच्छेदकता निरूपिका प्रकारता प्रकारता निरूपिका विशेष्यता विशेष्यता निरूपित अवच्छेदकता घटत्वे घटत्वे पुनः किञ्चित् न भासते इति कृत्वा सापि निरवच्छिन्ना विशेष्यांशे
तरी तद्धर्मनिष्ठ घटत्वनिष्ठ निरवच्छिन्न अवच्छेदकता निरूपिकाया अभेद संबंधावच्छिन्न प्रकारता घटनिष्ठा तन्निरूपिकाया विशेष्यता घटनिष्ठा तन्निरूपित निरवच्छिन्न अवच्छेदकता संबंधेन शब्दबोध कुत्र जायते? निरवच्छिन्न संबंधेन घटत्वेति घटत्वे जायते। हाँ आमाम निर्वचिन अवच्छेदकता संबंधेन अयम शब्दबोधः घटत्वे जायते, किंतु घटत्वे तद्धर्म भेदो नास्ति। तद्धर्म पदेन किं गृहीतम् आसीत्? दोनों कश्चित क्लेशः अस्ति। मलय आमाम याने तद्धर्म इत्युक्ते आमाम याने अस्ति अभवन् आमाम अत्रैव अस्मि नाम पश्यन् अस्मि अत्र तद्धर्मभेदः इत्युक्ते तत्र घटत्वभेदः नास्ति इति नास्ति। तद्धर्मपदेन अस्मै पूर्वं घटत्वं गृहीतं, घटत्वस्य भेदः अत्र घटत्वे नास्ति। तर्हि अत्र शब्दबोधो न स्यात्। आम् तद्धर्मभेदोऽपि कार्यः एतादृशं सम्बन्धेन शब्दबोधः उत्पद्यते, तत्र तद्धर्मभेदोऽपि एकं कारणं। तर्हि घटत्वे घटत्वभेदो नास्ति, अतः अत्र शब्दबोधो न स्यात्। इदं गृहीतं? पुनरेकवारं वदामि वा? स्पष्टमस्ति? आमां गृहीतं, आमां गृहीतं। अन्यैः सर्वैरपि? आं गृहीतं, आमां। तर्हि शब्दबोधो न स्यात्, अतः किं क्रियते? अयम् उपपादनीयः, कथम्? इतरवारकपर्याप्तिं निवेश्य। तर्हि किं क्रियते अस्माभिः? तद्धर्मनिष्ठ निर्वच्छिन्नत्वादिकं विशेषणमस्ति एव, तन्निर्वच्छिन्नत्वम् अनन्तरं वदामि। तेन इदानीं किं कृतम् इति सम्यक् ज्ञायते। तर्हि तद्धर्मनिष्ठ अवच्छेदकता भिन्ना या अवच्छेदकता तद् अनिरूपिकाया प्रकारता, तादृश प्रकारता निरूपित निरूपित विशेष्यता निरूपित अवच्छेदकता संबंधेन शब्द उद्धित्वावच्छिन्नं प्रति तद्धर्मभेदः कारणम् इति स्वीक्रियते। तर्हि अत्र कथं भवति? घटो नीलघट इत्यत्र घटे विद्यमाना या प्रकारता तस्याः अवच्छेदकं द्वयम्। एकं तु घटत्वम्, एकं नीलत्वम्। आमा दृश्यते। तर्हि इयं प्रकारता कीदृशी जाता? तद्धर्मनिष्ठ अवच्छेदकता भिन्ना या अवच्छेदकता, नाम घटत्वनिष्ठ अवच्छेद तद्धर्मपदेन घटत्वं, घटत्वनिष्ठ अवच्छेदकता भिन्ना या अवच्छेदकता नीलत्वनिष्ठ अवच्छेदकता तन्निरूपिका इयं जाता प्रकारता। मलय तर्हि तद्धर्मनिष्ठावच्छेदकता भिन्ना नीलत्वनिष्ठावच्छेदकता तन्निरूपिका इयं प्रकारता।
तर्हि निर्वचनत्वं निवेश्य पश्यामः तद्धर्मनिष्ठ निर्वच्छिन्न अवच्छेदकता भिन्ना या अवच्छेदकता तद अनिरूपिका या अभेद संबंधावच्छिन्न प्रकारता तन्निरूपित विशेष्यता निरूपित निरवच्छिन्न अवच्छेदकता संबंधेन शब्द बुद्धित्वावच्छिन्नं प्रति तद्धर्म भेद कारणम्। आगतम पुरस्तात्। तद्धर्मनिष्ठ निरवच्छिन्न अवच्छेदकता भिन्न अवच्छेदकता अनिरूपिका या प्रकारता अभेद संबंध अवच्छिन्न प्रकार अन्य सर्व पूर्वदेव अस्ति केवल एक अतिरिक्त अनिरूपकत्व निवेशितम् अस्माभिः। तद्धर्मनिष्ठ अवच्छेदकता भिन्ना या अवच्छेदकता तद अनिरूपिका या प्रकारता तादृश प्रकारता निरूपित विशेष्यता निरूपित निर्वच्छिन्न अवच्छेदकता संबंधेन शब्द बुद्धित्वावच्छिन्नं प्रति तद्धर्म भेद कारणम्। गृहीतम्। तर्हि मम कथने आलस्यं नास्ति, भवन्तः यावत्पर्यन्तं न जानन्ति अहं तावत्पर्यन्तं वक्ष्यामि, तस्मात् ज्ञात्वैव आम् इति वक्तव्यम्। तर्हि किं भवति, एतावान् आयासः सर्वैरपि क्रियते विश्वविद्यालयेन इति महाराजैः निलेश्वरमहोदयैश्च, तर्हि तत्र भवन्तः यदि अज्ञात्वा आम् इति वदन्ति चेत् सर्वेषां प्रयासः विफलो भवति, अथवा अज्ञात्वा आं कदापि न वक्तव्यं। तर्हि एतादृश इदानीं भवतां मया ह्यः उक्तं तद्रीत्या अयं कार्यतावच्छेदकसम्बन्धः जातः इदानीम्। एतादृशसम्बन्धेन शाब्दबोधं प्रति तद्धर्मभेदः कारणम्। एतद्भिन्नसम्बन्धेन यत्र शाब्दबोधः उत्पद्यते तत्र तु तद्धर्मभेदः न कारणम् इत्यर्थः जातः। तर्हि घटो नीलघटः इत्यत्र शाब्दबोधः कथं जायते, कथं जायते इत्युक्तौ तत्र कार्यतावच्छेदकसम्बन्धः कः भवति इति पश्यतु। घटः प्रकारः, घटे घटत्वं नीलत्वञ्च प्रकारः, तर्हि घटनिष्ठा या प्रकारता सा घटत्वनिष्ठ अवच्छेदकता भिन्ना या नीलत्वनिष्ठ अवच्छेदकता तन्निरूपिका भवति, अनिरूपिका न भवति। तर्हि अत्र शाब्दबोधः केन सम्बन्धेन जायते, तद्धर्मनिष्ठ अवच्छेदकता भिन्ना या अवच्छेदकता तद अनिरूपिकाया अभेद संबंधावच्छिन्न प्रकारता तन्निरूपित विशेष्यता निरूपित निरवच्छिन्न अवच्छेदकता संबंधेन शाब्दबोधः घटत्वे जायते। गृहीतम्। गृहीतम्। तर्हि एतादृशसम्बन्धेन शाब्दबोधः अत्र जायते, किन् तस्मात् अत्र तद्धर्मभेदः न कारणं, कुत्र कारणं, तद्धर्मनिष्ठ अवच्छेदकता भिन्नाया अवच्छेदकता तद् अनिरूपिकाया अभेदसम्बन्धावच्छिन्नप्रकारता तन्निरूपितविशेष्यतावच्छेदकसम्बन्धेन यदि शाब्दबोधः जायते चेत् तत्र तद्धर्मभेदः कारणम्। गृहीतम्। घटो नीलघट इत्यत्र अयं कार्यकारणभावः एव नास्ति इति आगतं। नास्ति, सम्यक्। घटो नीलघट इत्यत्र सम्बन्धः अन्ये वर्तते, एतादृशसम्बन्धेन तत्र शाब्दबोधः नैव उत्पद्यते, अतः तत्र तद्धर्मभेदस्य
न कारणत्वं। तर्हि तत्र तद्धर्मभेदो नास्ति चेदपि धर्मितावच्छेदके घटत्वे प्रकारतावच्छेदकभेदो नास्ति चेदपि क्षतिर् नास्ति, तत्र शब्दबोधः जायते। मलय आम् आम् महोदय गृहीतम्। हा पठामः तर्हि। कुत्र गतम्? घटो नीलघटः इत्याद्यन्वयबोधस्य प्रामाणिकत्वे अन्यत्र दर्शितरीत्या सोऽप्युपपादनीयः। हा इदानीं सम्यक् अस्ति। अग्रे ससः इत्यादि वाक्यात् जातित्वाद्यवच्छिन्नधर्मितावच्छेदकताक तद्धर्मावच्छिन्नप्रकारतावच्छेदकताक अभेदान्वयबोधस्य वारणाय तद्धर्मावच्छिन्न अवच्छेदकताक प्रकारतानिरूपित धर्मितावच्छेदक धर्मितावच्छेदकताकत्वं धर्मितावच्छेदकतावच्छेदकत्वं धर्मितावच्छेदकतावच्छेदकत्वप्रत्यासत्य शाब्दबोधं प्रति तद्धर्मभेदस्यापि पृथक् कारणत्वं कल्पनीयम्। इदानीं जातिमान् जातिमान् सः इत्युक्तौ धर्म जातित्वेन घटः भातः, तर्हि जातिमान् पुनः सः इत्यत्रापि प्रकारांशेपि घटत्वं जातित्वेन भातः भातम्, अतः तत्रापि प्रकारांशेपि जातिमान् इत्येव। जातिमान् जातिमान् इत्यत्र तु बोधः एवमेव, एतादृशशब्दप्रयोगश्चेत् कथञ्चित् वारयितुं शक्यते। सः सः इत्यत्र तु कदाचित् किं भवति, धर्मितावच्छेदकम् अन्यद् भवति, यतोहि तत्पदमस्ति तस्य एका नियतः कश्चित् अर्थो न भवति। द्रव्यं सः घटस्सः इति बोधयिष्या एव कश्चित् सः सः इति ब्रूते, अथवा इतोपि किञ्चित् नीलस्सः इति बोधयिष्या सः सः इति कश्चित् ब्रूते, तस्मात् तत्र तु शब्दबोधः इष्टः। इदानीम् अत्र तु सः इत्यत्र धर्मितावच्छेदकता कुक्षौ जातित्वेन घटत्वं भासते, सः पुनः इत्यत्र विधेयांशेपि जातित्वेन घटत्वं भासते इति कृत्वा अत्र धर्मितावच्छेदकं विधेयतावच्छेदकञ्च समानम्, अतः अत्र शाब्दबोधः नेष्टः, अतः अत्रापि अस्माभिः उपपादनं कर्तव्यम्। तत्पदेन घटत्वं गृहीतं, प्रकारांशे घटत्वं भासते, तर्हि तद्धर्मनिष्ठनिरवच्छिन्न एकं क्षणम् अहं किञ्चित् चिन्तयामि। सः सः इत्यादि वाक्यात् जातित्वाद्यवच्छिन्नधर्मितावच्छेदकताक तद्धर्मावच्छिन्नप्रकारतावच्छेदकताक अभेदान्वयबोधस्य वारणाय तद्धर्मावच्छिन्न अवच्छेदकताकप्रकारता निरूपित धर्मावच्छिन्न अवच्छेदकता सम्यक् अस्ति, धर्मावच्छिन्न अवच्छेदकताक प्रकारता निरूपित धर्मितावच्छेदकतावच्छेदकत्वप्रत्यासत्या शाब्द एवम्। अत्र धर्मितावच्छेदकतावच्छेदकत्वनिष्ठप्रत्यासत्या शाब्दबोधः उच्यते, धर्मितावच्छेदकं तु जातिः, धर्मितावच्छेदकतावच्छेदकं जातित्वम्, एवं प्रकारतावच्छेदकं जातिः प्रकारतावच्छेदकतावच्छेदकं जातित्वम्। तर्हि अत्र तद्धर्मपदेन जातित्वं गृहीतं,
जातित्वं प्रकारतावच्छेदकतावच्छेदकम् एवं खलु अत्र अभेदान्वयबोधः इष्टः वा नेष्टः वा अत्र नेष्टः तर्हि तद्धर्मपदेन जातित्वं गृहीतं तद्धर्मनिष्ठ जातित्वनिष्ठ अवच्छेदकता जातित्वनिष्ठ निर्वच्छिन्न अवच्छेदकता भवति तर्हि जातित्वनिष्ठ अवच्छेदकता निरूपिकाया अवच्छेदकता जातिनिष्ठ अवच्छेदकता तन्निरूपिका भवति प्रकारता अभेदसम्बन्धावच्छिन्न प्रकारता तादृश प्रकारता निरूपित विशेष्यता निरूपित अवच्छेदकता पुनः जातौ जातिनिष्ठ अवच्छेदकता निरूपित अवच्छेदकता पुनः जातित्व जातिमान जातिमान प्रकारः जातिमान जातिमान प्रकारता जातिमति प्रकारतावच्छेदिका भवति जातिः प्रकारतावच्छेदकता जातौ प्रकारतावच्छेदकतावच्छेदकं भवति जातित्वम् मलय आचार्य एवं विशेष्यं भवति जातिमान् विशेष्यता जातिमति विशेष्यतावच्छेदिका भवति जातिः विशेष्यतावच्छेदकता जातौ विशेष्यतावच्छेदकतावच्छेदकं भवति जातित्वम् तर्हि इदानीं पश्यतु विपरीतम् आगच्छामि जातित्वनिष्ठावच्छेदकता निरूपिका या जातिनिष्ठावच्छेदकता तन्निरूपिका अभेदसम्बन्धावच्छिन्ना जातिमन्निष्ठप्रकारता इदं गृहीतम् जातित्वनिष्ठावच्छेदकता निरूपिकाया जातित्वनिष्ठाव जातिनिष्ठावच्छेदकता तन्निरूपिकाया अभेदसम्बन्धावच्छिन्न प्रकारता तन्निरूपित विशेष्यता विशेष्यता निरूपित अवच्छेदकता जातौ तन्निरूपित अवच्छेदकता सम्बन्धेन शाब्दबोधः जातित्वे जायते एवं खलु तद्धर्म पुनः सर्वं वदामि एकवारं तद्धर्मनिष्ठ अवच्छेदकता निरूपक तद्धर्मनिष्ठ अवच्छेदकता निरूपिकाया अवच्छेदकता तन्निरूप तन्निरूपिकाया अभेदसम्बन्धावच्छिन्न प्रकारता तन्निरूपित विशेषतावच्छेदकतावच्छेदकता सम्बन्धेन शाब्दबुद्धिं प्रति तद्धर्मभेदः कारणम् कार्यकारणभावः कल्पनीयः एतादृशसम्बन्धेन शाब्दबोधः कुत्र जायते इति एकवारं दर्शयामि ततः परम् अत्र शाब्दबोधो न जायते इति वारयामि सः इत्यत्र जातिमाने विशिष्यविधया गृहीतः जातिमान जातिमान विधेयं किञ्चित् स्मरणे भवन्तः किञ्चित् वदन्तु
अनेन जातिमान प्रमेयवान इति उदाहरणं दत्तम्। प्रमेयवान् चेत् प्रमेयवान् प्रकारः प्रकारता प्रमेये प्रमेयवति प्रकारतावच्छेदकं प्रमेयत्वं प्रमेयं तदुपरि प्रमेयत्वं सम्भवति एवं सम्भवति। तर्हि जातिमान् प्रमेयवान् इति बुबोधयिषया सः सः इति वाक्यं प्रयुक्तं तत्र शब्दबोधः जायते। तर्हि तद्धर्मपदेन अस्माभिः प्रमेयत्वं गृहीतं। पश्यतु एकवारं विवृणोमि, सः इत्यत्र जातिमाने विशेष्यः, प्रकारांशे प्रमेयवान् प्रकारः। तर्हि प्रमेयवान् प्रकारश्चेत् प्रकारता प्रमेये प्रमेयवती प्रकारतावच्छेदकं प्रमेयं प्रकारतावच्छेदकता प्रमेये प्रकारतावच्छेदकतावच्छेदकं भवति प्रमेयत्वं। गृहीतम्? आम्। तर्हि तद्धर्मपदेन प्रमेयत्वं गृहीतं। तद्धर्मनिष्ठ निरवच्छिन्न अवच्छेदकता निरूपिकाया अवच्छेदकता तादृश अवच्छेदकता निरूपिकाया अभेदसम्बन्ध अवच्छिन्न प्रकारता तन्निरूपित विशेष्यतावच्छेदकतावच्छेदकता सम्बन्धेन शाब्दबोधः जातित्वे जायते। तत्र तद्धर्मभेदः अस्ति, प्रमेयत्वभेदः अस्ति। एवं खलु? आम् अस्ति। अस्ति, अतः अत्र शाब्दबोधः जायते। यत्र तु विधेयांशेपि जातिमन्तं बोधयितुं सः इति प्रयुक्तं तर्हि तत्र तु तद्धर्मपदेन जातित्वं गृहीतं। तद्धर्मनिष्ठ अवच्छेदकतावच्छेदकता निरूपित निरूपक अभेदसम्बन्धावच्छिन्नप्रकारता निरूपित विशेष्यतावच्छेदकतावच्छेदकता सम्बन्धेन शाब्दबोधः जातित्वे जायते। जातित्वे भवेत्, किन्तु तत्र तद्धर्मभेदो नास्ति, जातित्वभेदो नास्ति। जातिमान् जातिमान् इत्यत्र जातित्वभेदो नास्ति। किं जातम्? नाम जातिमान् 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 इत्यत्र जातित्वे जातित्वभेदो नास्ति। नास्ति विधेयांशे तद्धर्मपदेन जातित्वमेव गृहीतं। पुनः उद्देश्यांशे उद्देश्यतावच्छेदकतावच्छेदकता जातित्वे एव, तत्र तद्धर्मभेदो नास्ति। आमां। पूर्वं तु विधेयांशे प्रमेयत्वं गृहीतमासीत् तद्धर्मपदेन। उद्देश्यभुक्षौ तु उद्देश्यतावच्छेदकतावच्छेदकत्वं जातित्वे आसीत्, अतः तद्धर्मभेदः वर्तते। अतः अत्र शब्दबोधः जायते। एवञ्च सः सः इत्यादिवाक्यात् जातित्वाद्यवच्छिन्न धर्मितावच्छेदकताक तद्धर्मावच्छिन्नप्रकारतावच्छेदकताक अभेदान्वयबोधस्य वारणाय तद्धर्मावच्छिन्न अवच्छेदकताकप्रकारतानिरूपित धर्मितावच्छेदकतावच्छेदकत्वप्रत्यासत्या शाब्दबोधं प्रति तद्धर्मभेदस्यापि पृथक् कारणत्वं कल्पनीयम्। पङ्क्ति आयमर्था गृहीता भवता? पङ्क्त्यर्थम् एकवारं कथयतु। पङ्क्त्यर्थम् एकवारं कथयतु। सः सः इत्यादि वाक्यात् कीदृशबोधः वारणीयः अस्माभिः? जातित्वावच्छिन्न धर्मितावच्छेदकताक, नाम जातित्वावच्छिन्न अवच्छेदकतावच्छेदिकाया विशेष्यता अवच्छेदकता निरूपिका विशेष्यता। जातित्वावच्छिन्न धर्मितावच्छेदकताक, यत्र जातित्वावच्छिन्नं धर्मितावच्छेदकं नाम जातिः धर्मितावच्छेदिका।
जायत्वावच्छिन्न धर्मितावच्छेदकताक पुनः प्रकारांश गच्छति तद्धर्मावच्छिन्न प्रकारतावच्छेदकताक नाम जातित्वावच्छिन्न प्रकारतावच्छेदकताक पुनः अभेदान्वय बोधस्य वारणाय गृहीतम् आमाम् वारणाय तद्धर्मावच्छिन्न अवच्छेदकताक प्रकारता निरूपित धर्मितावच्छेदकतावच्छेदकत्व प्रत्यासत्याशादोदं प्रति तद्धर्मभेदस्यापि पृथक् कारणत्वम् स्पष्टमस्ति स्थापयामः अस्तु स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय